నారాయణీయం అంబదాం దశకం వల్సాసు బకాసు వధం तरलमधुकृद्वृन्दे वृन्दावनेथमनोघरे पशुपशिशुभिस्सागं वल्सानुपालनलोलुब हलधरसखो देव श्रीमन्विचेरिथ धारयन् गबलमुरली वेत्रं विहितजगदीरक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्बत्सम्पूरितं तरुवल्लरी सलिलधरणि गोत्रक्षत्रादिकं कमलापत बिलसदुलपे कान्दान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाजलमूर्धसु ललितमुरलीनाद सञ्चारयन् खलु वात्सगं क्वचनदिवसे दैत्यं वत्साकृतिं त्वमुदैक्षथाः प्रभस विचलल्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितं तमथ चरणे कुहजनमहावृक्षे चिक्षे निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणम् निपतनजवक्षुण्णक्षोणीरुहक्षतकान किवि परिमिलद् ब्रंदा वृन्दारका कुसुमोत्करै शिरसि भवतो वा हर्षाल्परिषन्ति नाम सुरभिलतमा मूर्धन्यूर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैस्सहेलमुदैरय झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलाल् कुसुमनिकरः स्वायं नूनं समेति शनैरिति जनदिवसे भूयो भूयस्तरे परुषा तपे तपनतनया पाथ पातुं गता भवदादयः चरितगरुदं प्रेक्षामासुर्बकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिव पिबति सलिलं गोपव्रादय भवन्तमभिद्रुतः सकिल निगिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगाल्त्रोट्या कोट्या तदा भवान् विभो खलजनभिदाचुञ्जुश्चञ्जु प्रगृह्य ददारतम् सपदि सहजागां सन्द्रष्टुं वामृतां खलु पूतनाम् अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयै याते तस्मिन् बग सुमनोगण किरति सुमनो वृन्दं वृन्दावनात् गृहमयथाः ललितमुरलीनादं दूरान्निशम्यवधूजनैः त्वरितमुपगम्या चनितजननी जनितजननी नन्दानन्द शौरे शौरेकुरुष्व ममामयान्